फिञ्जमाम् इत्यत्र इदानीं किं भवति फाण्डाहृति शब्दात् फिञ्जपि भवति मिमद शब्दात् नापि भवति इति एकः पक्षः वृत्तिकारस्य मतम् भाष्ये तु यथासङ्ख्यमेव इति स्थितम् भाष्यकारः तु तथा न वदति भाष्यकारस्य मतं किमस्ति यथासङ्ख्यमेव स्थितम् इति भाष्यकारः भाष्ये तु यथासङ्ख्यं पूर्वनिपातव्यवस्था तु तत्र एवमस्ति न अवश्यं सर्वत्र शास्त्रे आश्रीयते इति सर्वत्र तदनाश्रयणं न यथा संख्याभावसूचकम् इति कैयटः कैयटस्य मतं किमस्ति कैयटः वदति किं पूर्वनिपातव्यवस्था तु न अवश्यं सर्वत्र शास्त्रे न अवश्यं सर्वत्र शास्त्रे पूर्वनिपातनियमः अस्ति खलु अर्थात् अल्पास्तरमिति यस्य अल्पस्वराः भवन्ति तेषां पूर्वनिपातः इति नियमः अवश्यं करणीयः इति नास्ति कुत्र शास्त्रे शास्त्रे पारिभाषिककार्येषु अवश्यं करणीयम् इति नास्ति इति कैयटमतं तर्हि तदेव पश्यतु पूर्वनिपातव्यवस्था तु न अवश्यं सर्वत्र शास्त्रे आश्रीयते इति सर्वत्र अनाश्रयणं न यथासंख्यं भावसूचकम् इति अर्थात् यत्र यत्र अनाश्रयणं कस्य अनाश्रयणं पूर्वनिपातव्यवस्थायाः अनाश्रयणं यथासंख्य अभावसूचकं नास्ति यत्र यत्र पूर्वनिपातस्य अनाश्रयणम् अर्थात् पूर्वनिपातः न कृतः अल्पाच् तस्य इत्युक्ते तत्र तत्र यथासंख्यनियमः नास्ति इति न वक्तव्यम् एवं नास्ति तथा नियमः नास्ति इति कैयटस्य मतं कैयटमतम् एतत् भाष्यानुसारि कैयटमतं तेन किं भवति इदानीम् अस्माभिः रूपद्वयमपि करणीयं भवति वृत्तिकारस्य अपि कोपः मा भवतु भाष्यकारस्य अपि कोपः मा भवतु इति कृत्वा वयं रूपद्वयं कुर्मः कीदृशं फण्डाकृति शब्दात् न प्रत्ययोपि भवतु फिञ् प्रत्ययोपि भवतु एवं विमद शब्दादपि न प्रत्ययोपि भवतु फिञ् प्रत्ययोपि भवतु वृत्तिकारमतम् एकं भाष्यकारमतं भिन्नं तेन कारणेन रूपद्वयं पश्यतु फाण्डाहृतः इति शब्दः फाण्डाहृतः फाण्डाहृतः इति शब्दः तस्य कथं भवति फाण्डाहृतः मूलशब्दः फण्डाहृतः इति अस्ति तस्य अनन्तशब्दः अस्ति फाण्डाहृतः फाण्डाहृतस्य अपत्यम् इत्यर्थे फाण्डाहृति इति शब्दः अस्ति तस्मात् आरम्भः क्रियते फाण्डाहृतिः फाण्डाहृतस्य गोत्रापत्यं फाण्डाहृतिः मनोरमां पश्यतु फाण्डाहृतस्य गोत्रापत्यं फाण्डाहृतिः अत इञ् तस्य अपत्यं युवा इत्यर्थः फाण्डाहृतेः अपत्यं युवा इत्यर्थे फाण्डाहृतेः अपत्यं युवा इत्यर्थे किं भवति फाण्डाहृतेः युवा अपत्यं युवा इत्यर्थे कः प्रत्ययः भवति इदानीं प्रथमं न प्रत्ययं कुर्मः न प्रत्ययः इदानीम् उभयमपि भवति इति अस्ति उभयमपि भवति तर्हि फाण्डाहृति न फाण्डाहृति न
फाण्डाहृदि न प्रत्ययस्य इत्लोपः फाण्डाहृदि आ यस्येति च इति अकारलोप इकारलोपः यस्येति च इति इकारलोपः फाण्डाहृत् आ फाण्डाहृत इति शब्दः फाण्डाहृत इति शब्दः भवति तत् प्रथमशब्दः फाण्डाहृतः सिञ् प्रत्ययः भवति चेत् फाण्डाहृतायनि इति रूपं जानन्ति भवन्तः कर्तुं सिञ् फ इत्यस्य आयनि आयनादेशः सिञ् अस्ति इ अस्ति तत्र आयनि फाण्डा फाण्डाहृत आयनि यस्येति च इति अकारलोपः फाण्डाहृतायनि सुप्रत्ययरुत्त विसर्गे फाण्डाहृतायनि मयिमतः इति शब्दः एवमेव करणीयम् किमस्ति मिमतस्य अपत्यम् मिमतस्य अपत्यम् इत्यर्थे किं भवति मयिमति इति शब्दः मिमत शब्दः एकनिमेषः अत्र किञ्चित् कश्चन भेदः अस्ति मिमतस्य अपत्यम् तत्र एवं नियमः अस्ति सौवीरगोत्रादिति अत्र न सम्बध्यते इति वदति अर्थात् अस्मिन् विषये सौवीरगोत्र इति आवश्यकता नास्ति इति व्याख्यानं पश्यतु मिमतस्य अपत्यम् इत्येव विग्रहः अस्ति पश्यतु मिमतशब्दे सौवीरगोत्रादिति न सम्बध्यते व्याख्यानात् गोत्रत्वाभावात् चेति भावः तत्र व्याख्यानमेव शरणं तथा नास्ति इति तद कारणेन साक्षात् मिमतस्य अपत्यम् मयिमतः साक्षात् मिमतस्य अपत्यं कारणं मनोरमायाम् उक्तं किमस्ति मिमतस्य अपत्यम् इति विग्रहः मिमतशब्दे किं नास्ति सौवीरगोत्रादिति न सम्बध्यते कथं ज्ञायते व्याख्यानात् गोत्रत्वाभावात् चेति व्याख्यानतो विशेषप्रतिपत्ति तर्हि वयं पश्यामः किमस्ति मिमत न नित्त आदिवृद्धि मयिमत आ मयिमत आ यस्येति च इति अकारलोपे मयिमत आ मयिमतः इति रूपम् इत्युक्ते मिमतस्य अपत्यम् उत्तमनाम अस्ति वयम् अग्रे चिन्तयितुं शक्नुमः मिमत मयिमतायनि इति शब्दः अस्ति मयिमतायनि इति फिञ् प्रत्ययः मिमत फिञ् मिमत इत्यस्ति आदिवृद्धि मयिमत आयन आयनि मयिमत आयनि मयिमतायनि अग्रिमं सूत्रं पूर्वादिभ्यो ण्यः पूर्वादिभ्यो ण्यः अपत्ये अर्थे अत्र सौवीरेषु इति नास्ति सौवीरेषु इति निवृत्तम् पश्यतु अपत्यार्थे शेषपूर्ण सौवीरेषु इति निवृत्तम् तर्हि सूत्रार्थः किं भवति तस्यापत्यं तद्धिताः इति सर्वं भवति कुरु आदि प्रातिपदिकेभ्यः अपत्ये अर्थे ण्यप्रत्ययः स्यात् कुरु आदि गणः अस्ति कुरु आदिगणः गणपठितः गणे अस्ति कुरु आदिगणः
तर्हि गुरुवादिगणपठितशब्देभ्यः तस्यापत्यम् इत्यर्थे ण्यप्रत्ययः स्यात्। स्पष्टमस्ति सूत्रार्थम् इति कृत्वा सूत्रार्थः स्पष्टः, तेन अत्र तदुक्तं नास्ति। कुर्वादिभ्योऽण्यः अपत्यर्थे कौरव्या ब्राह्मणाः इति प्रयोगः। कौरव्याः कुरुर्नाम कश्चित् ब्राह्मणः। कुरु कुरुवो कुरु नास्ति, तत्र यत्र कुरुवंशस्य कुरु नास्ति एषः। कुरु नाम कश्चन ब्राह्मणः, अयं क्षत्रियः न। कुरुर्नाम कश्चित् ब्राह्मणः तस्य अपत्यम् पश्यतु, कुरुर्नाम कश्चित् ब्राह्मणः तस्य अपत्यम् इति विग्रहः। तर्हि कुरु ण्य प्रत्यये कुरु नकारस्य संज्ञालोपः कुरु य और गुणे कुरु उकारस्य और गुणे इति गुणः कुरो य अवादेशः उरव ओ इत्यस्य अवादेशः। तर्हि किं भवति? उरव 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 य आदिवृद्धि आदिवृद्धि आदिवृद्धि। तर्हि कौरव या कौरव्य कौरव या कौरव्य। तत्र किं भवति? वान्तोयि प्रत्ययेति वान्तोयि प्रत्ययेति स्मरतु, यचोयवायावः नास्ति, वान्तोयि प्रत्ययेति अवादेशः। तर्हि कौरव्या कौरव्यः इति रूपं भवति। कौरव्यः बहुवचन विवक्षा अस्ति इति कृत्वा कौरव्याः इति बहुवचन विवक्षा अस्ति। कौरव्याः। वावदूक्याः इति अपरः शब्दः। वावदूक्याः वावदूक्याः इति अपरः शब्दः। वावदूकस्य अपत्यानि इति वावदूक्याः। वावदूक शब्दः, वावदूक शब्दस्य वावदूक इति शब्दः, वावदूक शब्दात् किं भवति? तत्र सेवं यत् यस्य इति च इति अकारलोपः, तर्हि वावदूक या वावदूक्य वावदूक्य इति भवति। आदिवृद्धि आद्यवृद्धि आवश्यकता एवं पूर्वं वृद्धिरेव अस्ति। तत्र वावदूकस्य अपत्यानि इति भवति। वावदूक शब्दः यत् ण्य नकारस्य य यस्य च इति अकारलोपः वावदूक या वावदूक्य जस् प्रत्ययः। बहुवचन विवक्षा अस्ति, बहुवचन विवक्षा अस्ति इति कृत्वा जस् प्रत्ययः भवति। जस् प्रत्यये किं भवति? वावदूक्याः इति भवति। अस्तु, तत्र एक गणविषयकं सूत्रमस्ति। गणस्य कृते सम्राजः क्षत्रिये इति। सम्राजः क्षत्रिये इति। सम्राज शब्दात् क्षत्रियतः उत्पन्न क्षत्रियायाः उत्पन्नः इत्यर्थे अपत्यार्थे ण्यप्रत्ययः भवति इति। तत्र सम्राज इति कश्चन सम्राज तस्मात् क्षत्रिय सम्राजः क्षत्रियायाम् उत्पन्नम् अपत्यम् इत्यर्थे
पूर्वादिगणसूत्रमस्ति क्षत्रिय एवेति नियमार्थमिदं सम्राजो अन्यः इति पश्यामः। तर्हि सम्राज इति शब्दः सम्राज इति शब्दात् सम्राजः अपत्यं क्षत्रियः इति विग्रहवाक्यं भवति। सम्राजः अपत्यं क्षत्रियः इति सम्राजया सम्राजया सम्राज्य नपुंसकलिङ्गे सम्राज्यम् इति प्रयोगः भवति। सम्राजया सम्राज्यम् इति भवति। अन्यः भवति यदि क्षत्रियः नास्ति चेत् किं भवति सम्राजो अन्यः अर्थात् सम्राजः शूद्रादौ उत्पन्नः इत्यर्थः। क्षत्रियः नास्ति सम्राजः अपत्यमस्ति परन्तु शूद्रादौ उत्पन्नः न तु क्षत्रियाय। तर्हि सम्राजः शूद्रादौ उत्पन्नः इत्यर्थे सम्राजः सम्राजः अन्यः इति तत्र सम्राज शब्दः भिन्नः। तर्हि साम्राज्यम् इत्यपि रूपमस्ति साम्राज्यः इति पुल्लिङ्गे तु साम्राज्यः इति रूपं भवति। साम्राजो अन्यः सम्राजो अन्यः। सेनान्तलक्षणकारिभ्यश्च इति सूत्रम्। सेनान्तलक्षणकारिभ्यश्च सेनान्तलक्षणकारिभ्यः च इति सेनान्तलक्षणकारिभ्यः इति च इति च द्विपदं सूत्रम्। येभ्यः येभ्यः इत्युक्ते सेनान्तप्रातिपदिकेभ्यः लक्षणशब्दात् तथा कारी कारी इत्युक्ते शिल्पी इत्यादि शिल्पी तन्तुवायः कुम्भकारः नापितः एते सर्वे कारी तत् कार्यं करोति इति कारी तेभ्यः अर्थात् सेनान्तप्रातिपदिकेभ्यः लक्षणशब्दात् शिल्पवाची शिल्पिवाची इत्युक्ते कारिवाची प्रातिपदिकेभ्यः च अपत्यार्थे ण्यप्रत्ययः स्यात् इति अर्थः। किमस्ति येभ्यः ण्यः सेनान्त प्रातिपदिकात् सेना इति अन्ते भवति तादृश प्रातिपदिकात् अनन्तरं किमस्ति लक्षणशब्दात् पुनः किमस्ति शिल्पिवाचकशब्दात् इत्युक्ते कारिवाचिभ्यः कारिवाचिभ्यः कारिवाची कारी इति शिल्पी कारिवाचिभ्यः इत्युक्ते शिल्पिवाचिभ्यः कारी और कारिवाचिभ्यः किं भवति अपत्ये अर्थे ण्य इति प्रत्ययः भवति। ण्य ण्य प्रत्ययः ण्य प्रत्ययः अनुवर्तते अत्र ण्य प्रत्ययः पूर्वसूत्रात् अनुवर्तते पूर्वादिभ्यो ण्यः इति सूत्रात् ण्य इति अत्र अनुवर्तते। तर्हि पश्यतु प्रक्रियां पश्यामः। हारिषेण्यः इति रूपम् हारिषेण्यः हारिषेण्यः इति प्रथमं रूपम्। हारिषेण्यः इत्युक्ते किमस्ति हारिषेण्यः इति सेनान्तशब्दः हरिसेनः हरिसेनस्य अपत्यं हारिषेण्यः हरिसेनः इति अस्ति। हरिसेनस्य अपत्यम् इत्यर्थे सेनान्तशब्दः ण्य यस्येति च णकारस्य लोपः इत्संज्ञा लोपः य यस्येति च इति अकारलोपः हरिषेण हरिसेन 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 भवति हरिसेन्य भवति सकारस्य णत्वं षत्वविधायकं सूत्रमस्ति एति संज्ञायाम्
एति संज्ञायाम् इति षत्वम्। तर्हि किं भवति? एति षत्वम् इति आदिवृद्धिः तु भवत्येव वर्ण्या अस्ति। हारिषेण्य इति रूपं भवति। हारिषेण्य लक्षणशब्दात् लाक्षण्य समानं। लक्षणशब्दः एवमेवं यत् ण्यत् ण्या ण्या भवति नकारस्य लोपः लक्षणया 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 आदिवृद्धिलाक्षणया लाक्षण्य यस्य इति च इति अकारलोपः लाक्षण्य। अग्रे कारिः कारिः शिल्पी तस्मात् किं भवति? तन्तुवायः इति तन्तुवाय्यः इति तान्तुवाय्यः इति शब्दः। कारी इत्यस्य उदाहरणानि शिल्पी इत्यस्य। तस्मात् तन्तुवायस्य अपत्यम् तन्तुवायस्य अपत्यम् इत्यर्थे तन्तुवाय शब्दात् ण्य या अवशिष्यते आदिवृद्धि तान्तुवाय या अकारलोपः तान्तुवाय या तान्तुवाय्य सुप्रत्ययरुत्वे विसर्गे तान्तुवाय्यः। कुंभकारस्य अपत्यं कौम्भकार्यः समानं किमपि नास्ति नवीनं ण्य य अवशिष्यते आदिवृद्धि कौम्भकारी भवति कौम्भकारी य यस्य इति च इति इकारलोपः कौम्भकार या कौम्भकार्य कौम्भकार्य। नापितस्य अपत्यं नापित्यः। नापितः केशकर्तनं यः करोति सः नापितः। नापितस्य अपत्यं नापित्यः। नापितस्य अपत्यं नापित्यः। आदिवृद्धि तत्र नापित इत्येव शब्दः अस्ति मूलशब्दः एवं भवति। अस्तु अस्तु तर्हि इदानीं